यजमानस्य संकल्पितनागतोद्भवस्य नानामथेस्य यजमानस्य सर्वेषाणां सहकुटुम्बानां मम सबन्धुवर्गाणां मम यजमानस्य सबन्धुवर्गाणां सर्वेषाणां सहकारवर्गाणां भारतीयानां मम यजमानस्य सहकुटुम्बानां योगक्षेम स्थैर्यधैर्य वीर्यविजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ कायिक वाचिक मानसिक सांसर्गिक चतुर्विध पातक दुर्तक्षय द्वारा धर्मार्थ काम्य मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं तद्वारा अविच्छिन्न संतति अभिवृद्ध्यर्थं तद्वारा शरीरे देहारोग्यता सिद्धिद्वारा आयुष्य अभिवृद्ध्यर्थं सर्व अपमृत्यु निवारण सिद्ध्यर्थं यजमानस्य सहकुटुम्बानां सुखेन जीवन सिद्ध्यर्थं अधिदेवता प्रत्यधि देवता सहित आदित्यादि नवग्रह देवता शुभ आनुकूल्यता सिद्ध्यर्थं सूर्यग्रहण अस्मिन् देशे विदेशस्थान स्थित भारतीयानां सूर्यग्रहण दोष परिहारद्वारा सूर्यग्रह चंद्रग्रह अंगारकग्रह शनैश्चरग्रह अस्य यजमानस्य जन्मजातकरीत्या गोचाररीत्या अष्टम शनि अर्धाष्टम शनि कंटक शनि योग शनि दाम्पत्य शनि एलिन नाट शनि दोष परिहारार्थं शनैश्चरग्रह देवता अनुग्रह सिद्ध्यर्थं राहुग्रह अस्य यजमानस्य संकल्पितनागोत्रोद्भवस्य नानामथेस्य कुमारस्य कुमार्याः जन्मजातकरीत्या कालसर्पदोष निवारणार्थं सर्पदेवता अनुग्रह प्रसाद सिद्ध्यर्थं राहुग्रह देवता अनुग्रह प्रसाद सिद्ध्यर्थं केतुगण देवता प्रसाद सिद्ध्यर्थं मृत्युंजय देवता अनुग्रह प्रसाद सिद्धिद्वारा आदित्यादि नवग्रह देवता सहित मृत्युंजय दोष परिहारार्थं सर्व अपमृत्यु निवारण सिद्धिद्वारा समस्त दृष्टिदोष नरघोष समस्त प्रयोग बाधा निवारण सिद्ध्यर्थं विजयवल्ली समेत महासुदर्शन देवता अनुग्रह प्रसाद सिद्ध्यर्थं सुदर्शन स्वामी देवता प्रीत्यर्थं श्री श्री महालक्ष्मी देवी अनुग्रहेण सर्वत्र आमय बाधा निवारण सिद्धिद्वारा श्री महालक्ष्मी स्थैर्यधैर्यता सिद्ध्यर्थं महालक्ष्मी अनुग्रह कृपाकटाक्ष फलसिद्ध्यर्थं श्री वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवता अनुग्रह प्रसाद सिद्ध्यर्थं कालसर्प दोष निवारण सिद्ध्यर्थं पितृकृत दोष निवारण सिद्ध्यर्थं वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवता अनुग्रह प्रसाद सिद्ध्यर्थं श्री परमेश्वर मुद्दिश्य श्री परमेश्वर प्रीत्यर्थं अस्मिन् दिने आषाढ़मास प्रयुक्त अमायां महापर्वणि आश्लेष नक्षत्र युक्त अमायां महापर्वणि महापुण्यकाले अस्मिन् दिने यजमानस्य मम संकल्पित महागणपति देवता सहित आदित्यादि नवग्रह देवता सहित
సర్పసూక్త సర్పసూక్త దేవత దేవత వల్లీ దేవసేన వల్లీ దేవసేన సమేత సుబ్రహ్మణ్యేశ్వర సుబ్రహ్మణ్యేశ్వర స్వామి దేవత దేవత సహిత సహిత శ్రీ మహాలక్ష్మి శ్రీ మహాలక్ష్మి సహిత సహిత విజయవల్లి విజయవల్లి సమేత సమేత మహాసుదర్శన దేవత సహిత అమృత అమృత మృత్యుంజయ మృత్యుంజయ దేవత దేవత హవనాఖ్యం లక్ష్మి చెప్పండి హవనాఖ్యం లక్ష్మి హవనాఖ్యం కరిష్యమానః కరిష్యమానః తదంగత్వేన తదంగత్వేన మండపారాధనం మంటపారాధనం కరిష్యమానః కరిష్యమానః తదంగత్వేన తదంగత్వేన ఆదౌ ఆదౌ నిర్విఘ్నేన నిర్విఘ్నేన పరిసమ పరిసమ అవాప్యర్థం అవాప్యర్థం మహాగణాధిపతి మహాగణాధిపతి దేవత దేవత పూజాం పూజాం కరిష్యే తదంగ కలశారాధనమహం కరిష్యే కలశంగంధ పుష్పాక్షతైర్భ్యర్చ కంఠైర్దర్శమాశ్రదా మూలే తత్ర శ్రుత బ్రహ్మ మధ్యే మాతృనాథ క్షోధరాగ్ర సర్వే తద్దీపాబంధుర ఋగ్వేదోథ చతుర్వేద సామవేదోక్షద్రమణాంగే శ్రీదాసర్వే కలశాంబమాదాకలజేదాపతి పవిత్రే జిజ్ఞాసపద్ధరే ఆపోపాయతం సర్వం విశ్వాభూతాన్యాప ప్రాణాపాప పశుపాపో నమాపో మృతమాప సుమ్రాడాపో విరాడాప స్ఫురాడాప ఛందాకస్యాపో జ్యదీకృష్యాపో సత్యమాప సర్వా దేవత ఆపో భూత్వస్వరా పవో గంగే మరే కృష్ణ గోదావరి సరస్వతి నర్మదే కావేరి జలేస్మనదనేంద్రో భాగీరథే ప్రవిఖ్యాత పంచగంగా ప్రకీర్తితా ఆయాంతు పూజా ద్రవ్యాన్ని సంప్రోక్ష్య దేవం సంప్రోక్ష్య ఆత్మాన్ సంప్రోక్ష్య జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణద్వరాన శృణ్మన్నోతభస్సేతు సాధనం స్థాపయామి పూజయామి అసనీతే పునరస్మాత్ శిక్షపనం ప్రాణమహనో దేయ భోగం అమృతం వై ప్రాణ అమృతమాప ప్రాణాన్ స్థానం తావత్ మమ్రేతు భావేన బింబేస్మిన్ సమితిం కురు తదః ధ్యానం శుక్లాం ప్రధరం విష్ణుం అనేకదంతం భక్తానామేకదంతముపాస్మహే నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా మహాగణాధిపతయే నమః మహాగణాధిపతయే నమః మహాగణాధిపతయే నమః మహాగణాధిపతయే నమః మహాగణాధిపతయే నమః స్నపయామి మహేరణాయ చక్షసే ఉషధీర్వమాతరః ఆపో జనజధాతనః స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి అభిచంద్రాభృతమేన హిరణ్యాభిస్వాన్ధనో దేవసోమా గంధద్వారాంతరాధరగాన్నిత్యపుష్టాంగ్రేషిణీం శ్రీమహాగణాధిపతయే నమః శ్రీగంధాదిపరిమళద్రవ్యాన్ని సమర్పయామి పుండరీకానసముద్రస్య గృహాయ మే అక్షతైః పుష్పైः సంపూజయామి ఓం ఏకదంతాయ నమః ఓం గజకర్ణకాయ నమః ఓం వికటాయ నమః ఓం వినాయకాయ నమః ఓం గణాధ్యక్షాయ నమః ఓం గజాననాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం స్కందపూర్వజాయ నమః శ్రీమత్కుమారగురవే నమః వనస్పత్యుర్భవే దివ్యే సర్వదేవానాం ధూపోయం ప్రతిరుక్షతా ధూరసధూర్వధూర్వందం ధూర్వయంలో ృపమాగ్రాపయామి సాధ్యంద్రవత్ సంజక్కమ్మనేనాదోషం దీపం ప్రజత్సామ దేవాద్ పరమాత్మనే మహాగణాధిపతయే నమః సాక్షాత్ స్థాపిత దీపం సందర్శయామి సమర్పయామి భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాతు
रतन्द्वा सत्येन परिषञ्जामि नमस्तु स्वाहा महागणपतये नमः दाडिनि भरणये निवेदयामि ॐ प्राणाय स्वाहा ॐ पानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः मध्ये मध्ये भगवान् समर्पयामि सोपादो प्रक्षालयामि दातमनियं समर्पयामि कर्पूरे नागवल्ली दलयुतं मुक्ताचरणसमायुक्तं ताम्बूलं प्रतिगृह्यताम् ताम्बूलं समर्पयामि ताम्बूलचर्मणान्तरं शुद्धाचमनियं समर्पयामि नीराजनं हिरण्यपात्रं मधो पूर्णं ददाति मदव्योधानेति तथा ब्रह्मणमुपहरति एकदैव यजमान आदिस्ते च ददाति राज्यं भोज्यं स्वराज्यं वैराज्यं रामेत्यं राज्यं महाराज्यमाधिपत्यमजाम् नमः सर्वमङ्गलप्राप्त्यर्थं कर्पूरनीरामर्शयामि नीराजनान्तरं शुद्धाचमनियं समर्पयामि नमः पार्वतीपतये हर हर महादेव हर जय सुब्रह्मण्येश्वर स्वामी भगवान की जय ओम सम्मुखश्चे दन्तशकुलो गजकर्णकः लम्बोदरस्य प्रकटो विघ्नराजो गणाधिपः दुर्गणाध्यक्षः पालचन्द्रो गजानः वक्रतुण्डश्योत्पकर्णं हेरन्दस्कन्दपूर्वजः नामानि एप्पडे श्रीयादवी विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा कार्येषु विघ्नः जायते पुरुषादि विद्महे वक्रतुण्डाय धीमहि नमः प्रचोदयात् नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः गणपतये नमः सुवर्णदिव्य मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि धर्मान्तरकृतानि च नश्यन्ति विलक्षणपदे पापो हम्बापकर्मा हम्बापात्मा पापसम्भवः यादेवासिरनागतवत्सला अन्यदाचरणं नास्त्यत्वमेव चरणं मम भावेन रक्ष रक्षगणाधिपा महागणाधिपतये नमः भावनजात्मप्रदक्षिण नमस्कारान् समर्पयामि क्षेत्रमाच्छादयामि कामनाभ्यां विदयामि गीतं श्रावयामि अश्वारोहणं गजारोहणं वेदपारायणं शास्त्रपारायणं समर्पयामि नामोक्त्यादो पूजा क्रियादि जीवनं सम्पूर्णतः अङ्गात् सद्योवन्दे तमस्विदो क्रियाहीनं भक्तिहीनं गजाननं पूजितं त्वया मया त्वयादेव परिपूर्णं तदस्तु ते ध्यान आवाहनादि षोडशोपचारपूजनेन भगवान् सर्वात्मकः सर्वं श्रीमहागणपतिदेवता सुप्रीत सुप्रसन्नो वरदो भवतु महागणदेवता प्रसादं शिरसा गृह्णामि सहस्रपरमादेवी शतं मूलाशतां सर्वगुणहरतमय पापं दूर्वादस्वप्ननाशिनी भवति शतायुः पुरुषशतेन्द्रियायुष्येवेन्द्रिये प्रयतेतिष्ठदेयमास महागणदेवता सम्पूर्ण आयुष्याहुद्रस्तु मनस्सङ्कल्पहिद्रस्तु सकलकार्यता दिग्विजयताहिद्रस्तु सर्वापमृत्युं नश्यत्वाय वर्धतां दीर्घमायुः यज्ञेन यज्ञयन्तु देवा धर्मान् पूर्वे गाध्यायु देवाः गणपतये नमः स्थानं प्रवेशयामि क्षेमाय पुनरागमनाय च पूर्वोक्ते वङ्गनविशेषण विशिष्टायां सुभद्रौ आदित्याय अनुग्रहदेवतां नन्दबालाधं करिष्ये एवं सूर्यारिष्टे सम्प्राप्ते सूर्यपूजाञ्चकारये सूर्यध्यानं प्रवक्ष्यामि यजमानस्य सह कुटुम्बस्य आत्मपीडोपशान्तये वर्तमान वेढेन नमतं मर्त्यञ्च कृतार्थेन देवोजाति भवनाद्वस्येन हे होतारं विश्ववेदसं अस्य यज्ञस्य सूत्रकं रुद्राय प्रदेशते मिषुत्तमागृहे वैद्यमशन्तमकं हृदे रुद्रस्तस्मै रुद्राय नमोऽस्तु देवता प्रत्ययदेवता मण्डपमध्ये सूर्यगृहमावाहयामि स्थापयामि पूजयामि चन्द्राष्टे सम्प्राप्ते चन्द्रपूजा अंचकारये ध्यानं प्रवक्ष्यामि मनः पीडोपशान्तये ओमाप्याय स्वतमे तदेव श्रुतस्वं प्रश्नयामि सोमो प्रवीर्विश्वान् भेषजा विश्वशम्भुपमातश्च विश्वभेषजी गौरीमादि सलिलाङ्गप्रत्येकपदे भवते तादृशस्ति सूर्यग्रहस्य आग्नेय दिग्भागे तदेवता प्रत्यतदेवतासीत चन्द्रग्रहमावाहयामि स्थापयां पूजयामि पूजध्यानं प्रवक्ष्यामि यजमानस्य सह कुटुम्बस्य रोगपीडोपशान्तये अभागोरेताग्निसजन्मति गामस्वं पोषयित्नमासनो मृडातीदृशे ॐ उद्बुध्यस्वात्ने प्रतजागृह्ये नमष्टा भूते सुन्दरजयधामजञ्जा इदं विष्णुर्वचक्रमे त्रेधानुदते पदं सहस्रशीर्षापुरुषसहस्राक्षसहस्रपाद ॐ बुधार्ष्टेर सम्प्राप्ते बुधपूजा अंचकारयेत् सूर्यग्रहस्य ईशान्यदिग्भागे उदग्रहमावाहयामि स्थापयामि पूजयामि गुरुवर्ष्टेर सम्प्राप्ते गुरुपूजा अंचकारयेत् पुत्रकलत्रपीडोपशान्तये ॐ बृहस्पते तेद्रजोरः आद्यमद्विभातकृतमज्जनेषु यद्देरजक्षपदत्तप्रजा तत तस्मात् द्रवणन्दे चित्रम् ज्ञानपदमं पुरस्ताद् विषये
मदस्रुचो वेन आवह समुद्रया वमास्य पिष्ठा सतश्चजो नमसतश्च विवः विश्वदस्परि हवामहे जनेभ्यः अस्माकमस्त केवलः सूर्यग्रहस्य उत्तरदिग्भागे देवता प्रत्यय देवता हित बृहस्पतिग्रहमावाहयामि स्थापयामि बोधयामि शुक्रार्थे सम्प्राप्ते शुक्रपूजा अंशकारचेत् मोक्ष्यामि कणत्रपत्नी वेदोपशान्तये ओम विक्रन्ते अन्यद्य जतन्ते अन्यद्विषरूपयामि योरिवाधि मायावति सदाव भद्राते पुष्ण्यः राजरस्तो इन्द्राणि मातनारपत्ने महाविश्रभावस्य अपरञ्जन जलसामरते पतिः इन्द्रमर्पयपाहितो मन्दिराचार जाते विपत्सतस्य प्रणीते तव शोरशर्मन्नाभिवासन्ति कवयस्व यज्ञा सूर्यग्रहस्य प्राग्दिग्भागे अधिदेवता प्रत्यधिदेवता सहित शुक्रग्रहमावाहयामि स्थापयामि पूजयामि निश्चेत सम्प्राप्ते शनि पूजा अंधकारये ध्यानं प्रवक्ष्यामि प्राणपीडोपशान्तये अग्निभिस्करच्छन्नस्तवधूर्यः गातो वात्परपापश्रुतः स्वामगुं सुनद यमायुहता हविः यज्ञागच्छत्यग्नितो द्वारङ्कृतः तेन तु देता निन्नो विश्वा जाता न परिता बभूव कामास्ते जोमस्तन्नोस्तपजग्रस्यामपदजोरेणाम् पश्चिम दिग्भागे हि देवता प्रत्यय देवता शनीश्वर ग्रहमावाहयामि स्थापयामि पूजयामि राहुवृष्टेर सम्प्राप्ते राहुपूजा अंशकारये मोक्ष्यामि चक्षुः पीडोपशान्तये ओम गजानश्चित्रा भवदूते सदा वृद्धस्सखा आजङ्गो कृष्णरक्रमे तिसरन्मातरं मनः प्रियं शुभः शुभः जयकेत पृथ्वीमनो अन्तरिक्षेय दिवितेभ्यः सर्पेभ्यो नमः सूर्यग्रहस्य नैऋत्यदिग्भागे देवता प्रत्यदेवता सहित राहुं ध्यायामि आवाहयामि स्थापयामि पूजयामि ब्रह्मन्नकेतवेशोमर्यामेषते तमयन्तमस्मै चित्रक्षत्रचित्रतमं योधा वीरं बृहन्तं चन्द्रचन्द्राभरणतेजपस्वा देवानां पदवेः कवीनां सर्वविप्राणां महिषामृगाणां सेनारुद्रानागस्वतद्रवणानागं समपवित्रमत्ये भिन्ना वायुविदिग्भागे देवता प्रत्यय देवता हितकेतुगणमावाहयामि स्थापयामि बोधयामि आदित्याय सोमाय मङ्गलाय बुधाय च सूर्यग्रहणभ्यः केतवे नमः देवानां पदवेः कवीनां सर्वविप्राणां महिषामृगाणां सेनारुद्रानागस्वतद्रवणानागं समपवित्रमत्ये भिन्ना कलशे वाणी हिरण्यगर्भमावाहयामि स्थापयामि बोधयामि क्रमे त्रयधानस्य भागं सुरे सख्यायाते भद्रेशा लक्ष्मीर्निहिता च वाची लक्ष्मीनारायणमावाहयामि स्थापयामि पूजयामि प्रदेशते मिषुत्वमाय दुर्गहे माहिलाय क्षत्येकपदे हा चतुष्पदी नवपदे भूषी सहस्राक्षरा प्रमेभ्यो मन्ना वाणिगो गौरीशङ्करमावाहयामि स्थापयामि बोधयामि रत्नः पाशहस्ताच धीमहि वरुणः प्रचोदयामि वर्णश्रुधेव मध्याचमुलजाम अश्वराजके कलशे सकलतीर्थात्परिधराजादवतं ब्रह्मावरणमावाहयामि स्थापयामि पूजयामि यद्महे कालातीताधीमे तन्नो कालभैरव प्रचोदय अस्मिन् कलशे कालभैरवमावाहयामि स्थापयामि पूजयामि ओम भुजङ्गनाय विद्महे चक्षुश्रवणाय धीमहि तन्नः सर्प प्रचोदयात् सहस्रवणाय विद्महे सर्पराजाय धीमहि तन्नो अनन्तः प्रचोदयात् अस्मिन् कलशे वल्ली देवतेयः देवतामावाहयामि स्थापयामि पूजयामि सर्पराजमावाहयामि स्थापयामि पूजयामि तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् षण्मुखमावाहयामि स्थापयामि पूजयामि महाज्वालाय धीमहि चक्र प्रचोदयात् अस्मिन् कलशे विजयवल्ली समेत महासुदर्शन देवतां ध्यायामि आवाहयामि स्थापयामि पूजयामि ह्रीं श्रीं कमले कमलालये पठेद पठेदा श्रीं ह्रीं श्री महालक्ष्मी नमः अस्मिन् कलशे श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्ये श्री महालक्ष्मी देवीं ध्यायामि आवाहयामि स्थापयामि पूजयामि स्वस्त्रीं गमयामहे गन्धिं पुष्टिवर्धनम् उर्वारकलबन्धनान् मृत्योर्मुक्षीयमामृतात् मृत्युञ्जय सदाशिव देवतामावाहयामि स्थापयामि पूजयामि इष्टदेवतामावाहयामि कुलदेवतामावाहयामि अघोरेभ्यो नमस्ते अस्तुर्द्ररूपेभ्यः अघोरमावाहयामि स्थापयामि पूजयामि दुर्गा परमेश्वरीमावाहयामि स्थापयामि पूजयामि गणपतिगुम्भामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदः न शृण्वन्नोतिभिः अस्मिन् कलशे
गणपतिं लोकपालकमावाहयामि स्थापयामि पूजयामि क्षेत्रदेवतामावाहयामि स्थापयामि पूजयामि गामदीपं पोषयित्नमादनो मृडादिदृशे क्षेत्रपालकमावाहयामि स्थापयामि पूजयामि भजामहे ततो नो भजं कृते जगजगतवदन्नहोदय विद्विषोमधोजिः सदा वृषस्पतिर्वृत्रः विमृधोपसि इन्द्रः पुरकेतनः स्वस्तिदा भयङ्करः भयङ्करं लोकपालकमावाहयामि स्थापयामि पूजयामि देवदयानि हस्मान् स्वावेशो अनमेव भुवानः महे प्रतिदन्नाजहस्पदन्नजयदद्भवदेशञ्जदत्पदे वास्वनारायणमावाहयामि स्थापयामि पूजयामि प्राग्दिग्भागे इन्द्रं दिक्पालकमावाहयामि स्थापयामि पूजयामि दिग्भागे मेषवाहनाय अग्निदिक्पालकमावाहयामि स्थापयामि पूजयामि दिग्भागे यमं दिक्पालकमावाहयामि स्थापयामि पूजयामि दिग्भागे दिक्पालकमावाहयामि स्थापयामि पूजयामि पश्चिमदिग्भागे वर्णं दिक्पालकमावाहयामि स्थापयामि पूजयामि दिग्भागे वायुं दिक्पालकमावाहयामि स्थापयामि पूजयामि उत्तरदिग्भागे सोमं दिक्पालकमावाहयामि स्थापयामि पूजयामि दिग्भागे पशुपतिनाथमावाहयामि स्थापयामि पूजयामि इंद्रादिष्टदिक्पालकदेवता से दावादिक्रमेण सर्वाभ्यो देवी देवताभ्यो नमः तदंग प्राणप्रतिष्ठापनमहं करिष्ये ओम असने देवदस्माय क्षपन प्राणमिहनो देहि भोगं दोर्पस्येम सूर्यमच्चरन्तमनमदे मृडयान् स्वस्ति प्राणावतनां प्राणानि वैः समर्पयते स्वामिं सर्वजगन्नाथजावत् पूजापधानकम् प्रीतिभावेन कलहेऽस्मिन् कुम्भेऽस्मिन् पीठेऽस्मिन् मण्डपेऽस्मिन् सन्निधिङ्कुरा सर्वेभ्यो देवदेवताभ्यो नमः सद्यो जातं प्रपद्यामि अक्षरेण आवाहयामि सद्यो जातयवै नमो नमः आसनं सुपर्पजामि भवे भवेनादिपाद्यं सुपर्पजामि अधिभवे भवस्वमाम् हस्तयोः अर्घ्यमर्पयामि भवोद्भवाय नमः शमनीमर्पयामि रामदेवाय नमः रामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः रामदेवाय नमः स्नानं समर्पयामि वस्त्रमर्पयामि श्रेष्ठाय नमः उपवेदमर्पयामि रुद्राय नमः समर्पयामि कालाय नमः गन्धमर्पयामि कलविकरणाय नमः समर्पयामि बलविकरणाय नमः पूजयामि ॐ नमः महेश्वराय नमः शम्भवे नमः पिनाकिने नमः शेषराय नमः वामदेवाय नमः विरूपाक्षाय नमः कवर्णे नमः नीलोहिताय नमः निकराय नमः शूरपाणिये नमः वल्लभाय नमः विष्णाय नमः अंबिकाय नमः श्रीकण्ठाय नमः भक्तवत्सलाय भवाय नमः शरवाय नमः लोकेशाय नमः श्रीकण्ठाय नमः शिवाप्रियाय नमः उग्राय नमः कपाणे नमः कामारये नमः धगासुताङ्गासनलाक्षाय नमः कालकालाय नमः कुपाणधे नमः भीमाय नमः वटहस्ताय नमः मृगपाणये नमः जटाधराय नमः कैलासवासिने नमः कवचिने नमः कटोराय नमः त्रिपुरान्तकाय नमः वशाङ्काय नमः वृषभा ऊढाय नमः भस्मोहिग्रहाय नमः साप्रियाय नमः स्वरमयाय नमः त्रयीमूर्तये नमः ईशाय सर्वज्ञाय परमात्मने सोमसूर्याग्नि लोचनाय नमः विजय नमः यज्ञमयाय नमः सोमाय नमः पञ्चवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः गणेशाय दुर्दशाय नमः गिरीशाय नमः मानगाय नमः पुलिङ्गभूषणाय नमः भर्गाय नमः गतिप्रियाय नमः कृत्यवहते नमः पुराराते भगवते नमः प्रमथाधिपाय नमः मृत्युञ्जयाय नमः सूक्ष्मतनवे नमः जगद्व्यापे नमः जगद्गर्वे नमः व्योमकेशाय नमः महाजनमुद्राय नमः भूतपदे नमः स्थानवे नमः बुद्ध्याय नमः दिगम्बराय नमः अष्टमूर्तये अनेकापे सात्विकाय नमः शुद्धविग्रहाय शाश्वताय नमः खण्डपर्षदे नमः अजाय नमः पाशविमोचकाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नक्षत्रहराय नमः भगनेत्रपदे नमः अव्यक्ताय नमः सहस्राक्षाय नमः सहस्रपदे नमः वर्गप्रदाय नमः तारकाय नमः परमेश्वराय नमः स्कन्दाय नमः गुहाय नमः षण्मुखाय नमः पांशुकाय प्रभाय नमः पिङ्गळाय नमः कृत्तिकास्वनवे नमः ओं द्विषद्भुजाय नमः द्विषन्नेत्राय नमः ओं डम्भाय नमः प्रमडम्भाय नमः महाडम्भाय नमः वंशवृद्धिकराय नमः सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमो नमः सूर्याय नमः चन्द्राय नमः अंगारकाय मदग्रहाय नमः बृहस्पतये नमः भगवते शुक्राय नमः शनीश्वराय नमः राहवे नमः केतवे नमः इन्द्राय नमः अग्नये नमः यमाय नमः निरुतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः सर्वेभ्यो देवी देवताभ्यो नमः ऋग्वेदपुरुषाय नमः यजुर्वेदपुरुषाय नमः सामवेदपुरुषाय नमः अथर्वणपुरुषाय सर्वेभ्यो देवी देवताभ्यो नमः नानाविध परिमलभक्तपर कृतमा पूजामर्पयामि।